सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। प्रतिकर्म व्यवस्था सामान्येन निरूपिता। इदानीं विशेषतः प्रतिकर्म व्यवस्था निरूपणार्थं प्रक्रिया विरच्यते। एवमत्र प्रक्रिया अत्र नाम प्रतिकर्म व्यवस्थायां प्रक्रिया एवं वर्तते। शरीरमध्ये स्थितः सर्वशरीरव्यापकः सत्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः अन्तःकरणाख्यः अविद्याविवर्तो दर्पणादिवत् अतिस्वच्छः नेत्रादिद्वारा निर्गत्य योग्यान् घटादीन् विषयान् व्याप्य तत्तदाकारो भवति धृतताम्रादिवत्। आदौ अन्तःकरणं कीदृशम् इत्येतदुच्यते। अन्तःकरणाख्यः अविद्याविवर्तः इति। अविद्याविवर्तः नाम अविद्याकार्यम् अविद्यायाः परिणामः अन्तःकरणशब्दवाच्यः वर्तते। इदम् अन्तःकरणं शरीरमध्ये स्थितं वर्तते। नाम अस्य अन्तःकरणस्य मुख्यं स्थानं शरीरस्य मध्ये हृदयप्रदेशे हृदयपुण्डरीके वर्तते इत्येतत् शास्त्रप्रसिद्धम्। यद्यपि तस्य मुख्यं स्थानं शरीरस्य मध्यदेशो भवति, तथापि इदम् अन्तःकरणं सर्वशरीरव्यापकं भवति। अन्तःकरणम् इति नपुंसकं, किन्तु इह सर्वत्र
पुल्लिंगेन निर्देशो दृश्यते तत् कुतः अंतःकरणाख्यः अविद्याविवर्तः इत्यस्ति। विवर्तः इति इत्यस्य विशेषणत्वेन इदं सर्वम् उक्तं वर्तते। अविद्याविवर्तः इत्येतत् इत्ययं शब्दः पुल्लिङ्गः, तस्य विशेषणत्वात् एतत् सर्वं पुल्लिङ्गे वर्तते। यदि अंतःकरणम् इत्युच्यते चेत् सर्वं नपुंसकलिङ्गं भवेत्। सर्वशरीरव्यापकः इदम् अंतःकरणं शरीरं नखाग्रपर्यन्तं व्याप्य तिष्ठति। पूर्णं शरीरम् इदम् अंतःकरणं व्याप्नोति। कुतः एवम् अवगम्यते इति चेत् सर्वस्मिन्नपि शरीरे चेतना अनुभूयते। शरीरे अनुभूयमाना चेतना अंतःकरणं सर्वशरीरं व्याप्नोति इत्येतत् गमयति। यस्मात् चेतना सर्वशरीरे अनुभूयते, चिदाभासः संवेदना सर्वत्र अनुभूयते, नखाग्रपर्यन्तम् अनुभूयते, तस्मात् तत्र अंतःकरणं वर्तते इत्येतदपि अनुमातुं शक्यते। अपि च तत्र श्रुतिप्रमाणम् अपि वर्तते। सर्वशरीरव्यापकः सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः इत्येतद् विस्तरेण प्रायः पूर्वस्मिन् पाठे मया व्याख्यातमिति मन्ये। सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः इदम् अंतःकरणं पञ्चभूतानां सूक्ष्मपञ्चभूतानां सात्विकांशैः मिलितैः आरब्धं वर्तते इत्येतत् संप्रदाये उच्यते। वेदान्तसारः इत्यादिषु ग्रन्थेषु एवं वर्णितं भवति। सत्त्वप्राधान्येन सूक्ष्मपञ्चभूतारब्धः अंतःकरणाख्यः अविद्याविवर्तः। एवं अंतःकरणम् इति किञ्चित् द्रव्यं वर्तते। इदम् अंतःकरणं चैतन्यस्य प्रतिबिम्बग्रहणे समर्थं भवति। यद्यपि अंतःकरणं पंचभूतैः निर्मितं पांचभौतिकं, तस्मात् जडमिदम् अंतःकरणं, स्वरूपतः जडम् इदम् अंतःकरणं, तथापि अस्मिन् अंतःकरणे चित् प्रतिबिम्बग्रहण योग्यता वर्तते। तस्मादेव उच्यते दर्पणादिवत् अतिस्वच्छः इति। अंतःकरणाख्यः अयम् अविद्याविवर्तः दर्पणादिवत् अतिस्वच्छः। अत्र स्वच्छत्वम् इत्यनेन चित् प्रतिबिम्बग्रहण योग्यत्वम् एव विवक्षितं भवति। दर्पणादिवत् अतिस्वच्छः नेत्रादिद्वारा निर्गत्य, यद्यपि इदम् अंतःकरणं शरीरे एव तिष्ठति, तथापि इंद्रियद्वारा
इदम् अंतःकरणं बहिः गन्तुं शक्नोति। अंतःकरणस्य बहिर्गमनं नाम शरीरं त्यक्त्वा बहिर्गमनम् इति न। शरीरे स्थित्वा एव बहिः व्याप्नोति। यथा सूर्यस्य प्रकाशः सूर्ये एव स्थित्वा पृथिवीं व्याप्नोति। यद्यपि सूर्यस्य प्रकाशः पृथिव्याम् आगच्छति, तथापि सूर्यस्य प्रकाशः सूर्यदेशं न संपूर्णतः त्यजति। तद्देशं तं देशं त्यक्त्वा अत्र न आगच्छति, किन्तु तत्र स्थित्वैव केनचिदंशेन तत्र स्थित्वैव केनचिदंशेन बहिर्गच्छति। तथा अवगन्तव्यम्। यथा कश्चन स्वस्मिन् प्रकोष्ठे एव स्थित्वा स्वस्य गृहे एव स्थित्वा वातायनेन स्वस्य हस्तं बहिः अपसारयति, तथैव अंतःकरणम् अपि शरीरे स्थित्वा एव शरीरात् बहिः केनचिदंशेन गच्छति। केनचिदंशेन विस्तृतं भवति। तदेव अत्र उच्यते नेत्रादिद्वारा निर्गत्य इति। नेत्रादिद्वारा इत्युक्ते अंतःकरणं स्वयमेव शरीरदेशात् बहिरागन्तुं न शक्नोति। तदर्थं किञ्चित् द्वारमपेक्षते। तद्द्वारं किम् इत्युक्ते नेत्रादीनि पञ्च ज्ञानेन्द्रियाणि एव अंतःकरणस्य बहिर्गमने द्वाराणि भवन्ति। तस्मात् नेत्रादिद्वारा इत्युक्ते इन्द्रियद्वारा इत्यर्थः। पंच ज्ञानेन्द्रियद्वारा येन केनचित् ज्ञानेन्द्रियद्वारा नाम सर्वदा सर्वैः ज्ञानेन्द्रियैः अंतःकरणं बहिर्गन्तव्यम् इति नियमो नास्ति। कदाचित् नेत्रद्वारा बहिर्गच्छेत्, कदाचित् अन्यैः इन्द्रियैः अपि बहिर्गन्तुं शक्नोति। श्रोत्रद्वारा अपि कदाचित् बहिर्गन्तुं शक्नोति। तस्मादेव उक्तं नेत्रादिद्वारा निर्गत्य योग्यान् घटादीन् विषयान् व्याप्य। निर्गत्य किं करोति? यः योग्यः विषयः वर्तते। अत्र योग्यः इत्युक्ते इंद्रिय विषयत्व योग्यः यः कोऽपि विषयो भवति। यथा घटः चक्षुरिन्द्रिय योग्यो भवति, नाम प्रत्यक्ष योग्यो भवति। चाक्षुष प्रत्यक्ष योग्यता घटे वर्तते, किन्तु परमाणुषु तादृशी योग्यता नास्ति। तस्मात् नेत्रद्वारा अंतःकरणं परमाणुं प्रति न गच्छेत्। कुतो न गच्छेत् इत्युक्ते तस्य योग्यता नास्ति। यत् यः विषयः चक्षुरिन्द्रिय योग्यो भवति, तादृशम् एव विषयम् अंतःकरणं व्याप्नोति, चक्षुर्द्वारा गत्वा व्याप्नोति। योग्यान् घटादीन् विषयान् व्याप्य
अंतःकरणं शरीरात् बहिर्गत्वा विषयदेशं गच्छति। नाम यत्र विषयः वर्तते तं देशं गच्छति। तत्र गत्वा तं विषयं व्याप्नोति। विषयं व्याप्य तत्तदाकारो भवति। अंतःकरणं तस्य विषयस्य आकारं प्राप्नोति। यदि अग्रे घटः वर्तते, घटः प्रत्यक्षयोग्यो विषयः, तादृशं विषयम् अंतःकरणं चक्षुर्द्वारा गत्वा व्याप्नोति। व्याप्य घटाकारा भवति। इदानीम् अस्माकं मनसि एवं चित्रं करणीयम्। शरीरे अंतःकरणं तिष्ठति। वस्तुगत्या अंतःकरणं शरीरं न त्यजति, किन्तु शरीरात् अंतःकरणं शरीरे स्थित्वा एव ततः दण्डरूपेण बहिर्गच्छति। बहिर्गत्वा अग्रे यो विषयः वर्तते तं विषयं व्याप्य तदाकारताम् आप्नोति। इत्युक्ते अंतःकरणम् इदानीं कुत्र कुत्र अस्ति? शरीरे तु अस्ति एव पूर्वमेव। तेन सह विषयदेशे अप्यस्ति। विषयदेशे विषयाकारतां प्राप्य अंतःकरणं तिष्ठति। अपि च मध्ये अप्यस्ति। शरीरविषययोः मध्ये अंतराले यः देशो वर्तते तत्र दण्डरूपेण, ट्यूबलाइट रूपेण अंतःकरणं तिष्ठति। विषयान् व्याप्य तत्तदाकारो भवति। अंतःकरणं तदाकारताम् आप्नोति। अत्र दृष्टान्तः द्रुतताम्रादिवत् इति दृष्टान्तः। यथा ताम्रादिधातवः द्रुताः सन्तः मूषायां सिक्ताः तदाकारताम् आप्नुवन्ति। तथैव अंतःकरणम् अपि विषयदेशं गत्वा विषयाकारं प्राप्नोति इत्यभिप्रायः। क्वचित् एवमपि दृष्टान्तः उक्तो वर्तते। यथा वेदान्तपरिभाषायाम् एवम् उदाहरणं दृष्टं वर्तते। तद्यथा तडागोदकं छिद्रान् निर्गत्य छिद्रान् निस्सृत्य कुल्यात्मना केदारेषु प्रविश्य केदाराकारं भवति इत्यादि। तत्र एवं दृष्टान्तः अभिहितो वर्तते। कस्मिंश्चित् तडागे उदकं वर्तते, जलं वर्तते। पूर्वं किं कथमस्ति इति चेत् उदकं तडागे एव अस्ति, किन्तु कश्चन तस्मात् तडागादारभ्य स्वकीयक्षेत्रं यावत् स्वकीयकृषिक्षेत्रं यावत् किञ्चित् किं करोति, कुल्यां करोति। कुल्या नाम कैनाल इत्युच्यते खलु। कश्चन खातविशेषः येन जलं तडागात् क्षेत्रं गन्तुं शक्नोति, तादृशं खातविशेषं निर्मिमीते। तदा किं भवति, तडागे स्थितम् उदकं
कुल्यात्मना नाम कुल्याद्वारा क्षेत्रं प्रविशति। यदा तत् उदकं क्षेत्रं प्रविशति तदा किं भवति? क्षेत्ररूपेण उदकं तिष्ठति। प्रायः उदकस्य अयमेव स्वभावः। यत्र उदकं प्रविशति, यस्मिन् प्रदेशे उदकं प्रविशति तद्रूपम् उदकं भजते। यदि उदकं कस्मिंश्चित् पात्रे स्थाप्यते चेत् पात्रस्य रूपम् उदकं भजते खलु। यथा अस्य चषकस्य यद्रूपं तदेव अस्मिन् वर्तमानस्य उदकस्यापि रूपं भवति। तथैव यदा कुल्यात्मना नाम कुल्याद्वारा उदकं केदारे प्रविष्टं भवति तदा उदकं केदाररूपं प्राप्नोति। केदारः नाम क्षेत्रम् इत्यर्थः, कृषिक्षेत्रम्। एवमेव यदि शरीरं तडागत्वेन कल्प्यते, शरीरे वर्तमानम् अंतःकरणं तडागे स्थितम् उदकम् इति कल्प्यते, चक्षुरादि इन्द्रियाणि कुल्यारूपेण परिकल्पयितुं शक्यन्ते, कैनाल रूपेण। तत्र वर्तमानः विषयः केदाररूपेण कल्पयितुं शक्यते। तदा अंतःकरणं चक्षुर्द्वारा निर्गत्य विषयदेशं गत्वा विषयाकारेण विषयाकारतां प्राप्नोति इति इयं प्रक्रिया वर्तते वेदान्तशास्त्रे। अस्य च सौरालोकादिवत् झटित्येव संकोच विकासौ उपपद्येते। इदानीं कश्चन एवं चोदयेत्, इदम् अंतःकरणं कथं तावद्दूरं तावत् शीघ्रं गन्तुं शक्नोति? यथा कदाचिदस्माकम् अंतःकरणं अतियोजन दूरे स्थितं सूर्यमण्डलम् अपि गच्छति, चन्द्रमण्डलम् अपि गच्छति। चन्द्रलोके यदि कश्चन गन्तुम् इच्छति चेत् कति दिनानि आवश्यकानि सन्ति इति चेत् बहूनि दिनानि आवश्यकानि भवन्ति। किन्तु अस्माकम् अंतःकरणं झटित्येव गच्छति। तत् कथम् इति चेत् तत्तु अंतःकरणस्य स्वभावः। यथा प्रकाशस्य स्वभावः कीदृशः इति चेत् प्रकाशः झटित्येव गच्छति, सौरालोकः झटित्येव गच्छति, तत्र समयापेक्षा नास्ति। यदि वयम् इतः दिल्ली पर्यन्तं गच्छामश्चेत् तत्र समयः अपेक्षते। किन्तु यदि सौरालोकः इतः दिल्ली पर्यन्तं वा अन्यत्र वा गच्छति चेत् न केवलं सौरालोकः, यदहं वदामि तस्य यानि इलेक्ट्रोमैग्नेटिक तरंगानि सन्ति, तरंगाः सन्ति, ते अपि झटित्येव अन्यत्र गच्छन्ति खलु। देहली नगरम् अपि झटित्येव गच्छन्ति, यदा अहं वदामि तत्क्षणमेव गच्छन्ति। तथैव केचन विदेशे अपि शृण्वन्तः सन्ति, तत्रापि गच्छति। तथैव अंतःकरणस्याप्ययं स्वभावः यत् झटिति विषयदेशगमनं। तस्य च सौरालोकादिवत्, तस्य अंतःकरणस्य सौरालोकादिवत्
झटित्येव संकोच विकासौ उपपद्येते। झटित्येव संकोचम् अपि प्राप्तुं शक्नोति, झटित्येव विकासम् अपि प्राप्तुं शक्नोति। यदि कश्चन विषयः पुरतस्तिष्ठति, अस्माकं नेत्रम् उन्मिषति, तदा झटित्येव अंतःकरणं विषयदेशपर्यन्तं विकसति। यदि मम नेत्रे निमील्येते, तदा झटित्येव अंतःकरणं विषयदेशं त्यक्त्वा अंतः प्रविशति, संकुचति। स च सावयवत्वात् परिणममानो देहाभ्यन्तरे घटादौ च सम्यक् व्याप्य देहघटयोर्मध्ये अपि चक्षुर्वत् अविच्छिन्नोऽप्यवतिष्ठते। स च तत् अंतःकरणम्, अत्रापि सः इत्येव उक्तम्। कुतः तत्र पूर्वं पुल्लिङ्गे निर्दिष्टो वर्तते अविद्या विवर्तः इति, तस्माद् इहापि पुल्लिङ्गे एव निर्देशो दृश्यते। इदम् अंतःकरणं सावयवम्, न तु आत्मवत् निरवयवं द्रव्यम्। तस्मात् सावयवत्वात् अंतःकरणे परिणामः संभवति। यत् सावयवं भवति तस्य परिणामः शक्यते, निरवयवस्य परिणामो न शक्यते। यथा ब्रह्मणः परिणामः नास्ति इत्येतत् अस्माभिः वेदान्ते बहुवारम् उच्यते, किन्तु अंतःकरणं सावयवं भवति इत्यतः परिणममानः देहाभ्यन्तरे घटादौ च सम्यक् व्याप्य एकमेव अंतःकरणं सकृदेव युगपदेव देहाभ्यन्तरे अपि व्याप्नोति, सम्यक् व्याप्य तिष्ठति। यदा देहाभ्यन्तरे व्याप्नोति तस्मिन्नेव काले घटादौ विषये अपि व्याप्य तिष्ठति। देहाभ्यन्तरे घटादौ च सम्यक् व्याप्य, देहाभ्यन्तरे च घटादौ च विषयेषु च सम्यक् व्याप्नोति। अपि च देहघटयोर्मध्ये अपि, न केवलं देहे घटे च, किन्तु देहघटयोर्मध्ये अपि चक्षुर्वत् अविच्छिन्नोऽप्यवतिष्ठते। अविच्छिन्नः अवतिष्ठते नाम देहे अपि वर्तते, घटे अपि वर्तते, देहघटयोर्मध्ये अपि अविच्छिन्नस्तिष्ठति। यदि अन्यत् किञ्चित् वस्तु बहिर्गच्छति तर्हि प्रायः विच्छेदो भवति, किन्तु अंतःकरणस्य विच्छेदो न भवति। अत्र दृष्टान्तः चक्षुर्वदिति। चक्षुर्वत् अविच्छिन्नः इति दृष्टान्तः। तत्र व्याख्यानं पश्यामः। अविच्छिन्नः यथा चक्षुः अदृष्टवशात् जीवद्दशायां शरीरं न त्यजति अन्धत्वप्रसंगात्, नापि मध्ये व्यवच्छेदः खण्डितत्वप्रसंगात्, मनस्संयुक्तेन्द्रियस्य विषयेन सह संयोगाभावेन अग्राहकत्वप्रसंगाच्च एवं मनसोऽपीति भावः। यथा चक्षुः, अतः दृष्टान्तः व्याख्याने विस्तरेण उच्यते। जीवद्दशायां चक्षुः
अस्माकं शरीरं न त्यजति। यावत्पर्यन्तं वयं जीवन्तः स्मः तावत्पर्यन्तं चक्षुरिन्द्रियं शरीरदेशे एव तिष्ठति। कुतः? यदि चक्षुः शरीरं त्यजति, यदि कञ्चित् विषयं पश्यामः, यदा कञ्चित् विषयं पश्यामः तदा यदि चक्षुरिन्द्रियं शरीरदेशं त्यक्त्वा बहिर्गत्वा विषयं पश्यति इति भवति चेत् तदा किं भवेत्? वयम् अन्धाः भविष्यामः। यथा कश्चन किञ्चित् कार्यार्थं स्वकीयं गृहं त्यक्त्वा बहिर्गच्छति, कार्यं समाप्य पुनः गृहम् आगच्छति, प्रत्यागच्छति, तथैव यदि चक्षुरिन्द्रियम् अपि एवं वदति, मया कश्चित् विषयः द्रष्टव्यः, तस्मादहं शरीरदेशं त्यक्त्वा बहिर्गच्छामि, विषयं दृष्ट्वा प्रत्यागच्छामि। एवं चक्षुः शरीरं त्यक्त्वा बहिरागत्य विषयं दृष्ट्वा न प्रत्यागच्छति खलु। शरीरे स्थित्वा एव, शरीरे तिष्ठन् एव चक्षुरिन्द्रियम् अपि विषयदेशं प्रति गच्छति, विषयस्य ग्रहणं करोति। अपि च यदि शरीरगोलके स्थित्वा एव विषयं पश्यति तदा मध्ये अपि व्यवच्छेदः न स्यात्। नाम शरीरम् अत्रैव स्थित्वा, नाम मम चक्षुरिन्द्रियम् अत्र शरीरे एव स्थित्वा विषयदेशं प्रति गच्छति, तदा मध्ये अपि व्यवच्छेदः न स्यात्। मध्ये व्यवच्छेदः अस्ति चेत् तत्र चक्षुरिन्द्रियस्य यः भागः बहिर्गतः तस्य मम शरीरे स्थितस्य चक्षुरिन्द्रियस्य च व्यवच्छेदो भवेत्, किन्तु तथा भवितुं नार्हति। तदेवोच्यते यथा चक्षुरदृष्टवशात् जीवद्दशायां शरीरं न त्यजति अन्धत्वप्रसङ्गात्। यदि चक्षुरिन्द्रियं शरीरं त्यक्त्वा गच्छति चेत् अन्धत्वप्रसङ्गः स्यात्, नाम वयम् अन्धाः भवेम, किन्तु तथा न भवति। नापि मध्ये व्यवच्छेदः, मध्ये अपि व्यवच्छेदो न भवति। यदा चक्षुः विषयं गृह्णाति तदा मध्ये अपि व्यवच्छेदो नास्ति। शरीरविषययोर्मध्ये चक्षुरिन्द्रियस्य व्यवच्छेदः नास्ति। यदि व्यवच्छेदः अस्ति चेत् विषयग्रहणं कर्तुं न शक्यते, मध्ये व्यवधानं भवेत्। मनस्संयुक्तेन्द्रियस्य विषयेन सह संयोगाभावेन अग्राहकत्वप्रसङ्गाच्च यदि चक्षुरिन्द्रियं बहिरेव न गच्छति, अन्तरेव तिष्ठति इत्युच्यते चेत् तदा चक्षुरिन्द्रियस्य विषयेन सह संयोगः एव न स्यात्। कुतः? विषयः बहिरन्यत्र क्वचिदस्ति, विषयः अत्र न आगच्छति। यदि अहं चन्द्रं पश्यामि, अहं यदा चन्द्रं पश्यामि तदा चन्द्रः उपरि अस्ति खलु, दूरे अस्ति, चन्द्रः इह न आगच्छति। तस्मात् मम चक्षुरिन्द्रियम् एव तत्र गच्छेत्, तदा एव मम विषयग्रहणं भवेत्, अन्यथा न भवेत्। तस्मात् चक्षुः बहिर्देशं गच्छति इत्येतत् अस्माभिरभ्युपेयं भवति, किन्तु शरीरं त्यक्त्वा बहिर्न गच्छति, मध्ये अपि व्यवधानं नास्ति इत्येतत् चक्षुरिन्द्रियस्य स्पष्टम्। तथैव अन्तःकरणस्यापि, अन्तःकरणम् अपि जीवद्दशायां शरीरे तिष्ठति, शरीरे स्थित्वा एव बहिः विषयदेशं प्रति गच्छति।
यदा विषयदेशं गच्छति तदा मध्ये अपि व्यवधानं न स्यात्, व्यवच्छेदः न स्यात् इत्येतदुच्यते। देहघटयोर्मध्ये अपि चक्षुर्वत् अविच्छिन्नः अवतिष्ठते, मध्ये अपि अविच्छिन्नः अवतिष्ठते। तत्र देहे इदानीं किं भवति इति चेत् अन्तःकरणस्य भागत्रयं भवेत्। त्रयः भागाः अन्तःकरणस्य भवन्ति। एकः भागः शरीरे एव तिष्ठति, शरीरे वर्तमानः भागः एकः भागः, विषयदेशे वर्तमानः भागः अपरः भागः, शरीर विषययोः अन्तराले यः भागः वर्तते सः अपरः। एवं अन्तःकरणस्य त्रयो भागाः जाताः। यथा दृष्टान्ते तडागोदकं, तडागे वर्तमानम् उदकं तडागोदकम् इत्युच्यते। तडागः नाम कश्चन जलाशयः, जलाशये वर्तमानम् उदकं जलाशयोदकम् इत्युच्यते। ततः परं जलाशय क्षेत्रयोर्मध्ये या कुल्या वर्तते, कुल्यायां यदुदकं वर्तते तत् कुल्योदकम् इति वक्तुं शक्यते। ततः परं क्षेत्रे यत् उदकं वर्तते तत् क्षेत्रोदकम् इति वक्तुं शक्यते। तथैव इहापि शरीरदेशे यत् अन्तःकरणम् अस्ति सः एकः भागः, शरीरविषययोः अन्तराले यत् अन्तःकरणम् अस्ति तत् अन्तःकरणस्य अपरः भागः, विषयदेशे यदन्तःकरणं वर्तते तत् अन्तःकरणस्य अन्यो भागः। एवं अन्तःकरणम् एव यद्यपि एकमेव अन्तःकरणं तथापि भागत्रयं जातं तस्य। तदेवोच्यते। तत्र इदानीं तेषां नामकरणं क्रियते। त्रयाणामपि भागानां नामानि क्रियन्ते ग्रन्थकर्तृभिः। नामकरणसमयः अयम्। तत्र देहे अन्तःकरणभागः अहङ्काराख्यः कर्ता इत्युच्यते। तत्र नाम येषु अन्तःकरणेषु येषु अन्तःकरणभागेषु देहे यः अन्तःकरणभागः वर्तते सः अहङ्कारः कर्ता इति च उच्यते। तस्य नाम अहङ्कारः इत्यप्यस्ति। नाम देहे यत् अन्तःकरणं वर्तते प्रायः तदेव अन्तःकरणं वयम् अहम् इति वदामः। यदा अहम् इति वदामः प्रायः तस्य तदन्तःकरणम् एव अहं प्रत्ययस्य विषयो भवति। तस्मात् तस्य अन्तःकरणस्य अहङ्कारः इति एका संज्ञा, अपरा संज्ञा कर्ता इति। अहङ्काराख्यः कर्ता इति उच्यते। प्रायः वेदान्तेषु वेदान्ताचार्याः इममेव भागं अहङ्कारः इत्युच्यन्ते। अत्र ग्रन्थकर्तृभिः कर्ता इति संज्ञा
प्रदत्ता वर्तते। कर्ता इत्युच्यते। देहविषयमध्यवृत्ति दण्डायमानस्तद्भागः। इदानीं द्वितीयः भागः। द्वितीयभागः कः इत्युक्ते देहविषययोः मध्ये यः दण्डायमानः भागो वर्तते, नाम दण्डरूपः यः भागो वर्तते, अयं भागः दीर्घो भवति। कियान् दीर्घः भवति इत्युक्ते देहविषययोः मध्ये यावान् देशः अस्ति तावान् अस्य दैर्घ्यं भवेत्, तावदस्य दैर्घ्यं भवेत्। यदि विषयः चन्द्रः तर्हि अस्य मध्यभागस्य दैर्घ्यम् इतः आरभ्य चन्द्रमण्डलं यावत् भवेत्। अनेकयोजनानां दैर्घ्यं स्यात् तत्र। अवगम्यते खलु? यदि विषयः अत्रैव तिष्ठति तर्हि तावत् दैर्घ्यं न स्यात्, किन्तु यदि विषयः दूरे वर्तते चेत् दैर्घ्यम् अधिकं भवेत्। दण्डायमानः नाम दीर्घः भागः इत्यर्थः। तद्भागः वृत्तिज्ञानाख्यः। अयमेव भागः वृत्तिज्ञानम् इत्युच्यते। वृत्तिज्ञानम् इति एका संज्ञा, क्रिया इत्यपि अपरा संज्ञा। क्रिया इत्युच्यते। वृत्तिज्ञानाख्यः भागः क्रिया इत्युच्यते। एका संज्ञा वृत्तिज्ञानम् इति, अपरा संज्ञा क्रिया इति। अत्र क्रिया इत्युक्ते ज्ञानं, ज्ञानक्रिया एव विवक्षितम्। ज्ञाने अपि यदा वृत्त्यात्मकं ज्ञानं भवति तत्र क्रियांशः अपि कश्चित् वर्तते, तस्मात् क्रिया इत्युच्यते। विषयव्यापकस्तद्भागः विषयस्य ज्ञानकर्मत्व संपादकम् अभिव्यक्तियोग्यत्वम् इत्युच्यते। इदानीं तृतीयः भागः विषयव्यापकस्तद्भागः। तस्य यः भागः विषयं व्याप्य तिष्ठति, नाम विषयदेशे वर्तमानः अंतःकरणस्य भागः, अयं भागः विषयस्य ज्ञानकर्मत्व संपादकम्। अयमेव भागः विषयस्य ज्ञानकर्मत्वं संपादयति। ज्ञानकर्मत्वं नाम ज्ञानस्य कर्मत्वं। कर्म, ज्ञानस्य कर्म इत्युक्ते किम् इति चेत् ज्ञानस्य यत् फलं वर्तते, ज्ञानस्य फलं किम्? आवरणनिवृत्त्यादिरूपं ज्ञानस्य फलम्। यदि कस्यचित् विषयस्य अज्ञानस्य निवृत्तिर्भवति, आवरणनिवृत्तिर्भवति, विषयस्य अभिव्यक्तिर्भवति, तदेव ज्ञानस्य फलम्। तादृश फलं यस्मिन् वर्तते तदेव ज्ञानस्य कर्म इत्युच्यते। ज्ञानक्रियाजन्य फलस्य संपादकम्। ज्ञानकर्मत्व संपादकम् इत्युक्ते ज्ञानक्रियाजन्य फलस्य संपादकम् इत्यर्थः।
ज्ञानक्रियायाः यत् फलं वर्तते, किम् आवरणनिवृत्त्यादिरूपं विषयाभिव्यक्त्यादिरूपं फलं, तस्य सम्पादकः भागः सः विषयव्यापकः भागः। विषयदेशे वर्तमानः अंतःकरणस्य भागः, तस्य भागस्य संज्ञा क्रियते अभिव्यक्तियोग्यत्वम् इति। अभिव्यक्तियोग्यत्वम् इति उच्यते। अभिव्यक्तियोग्यत्वम् इति तस्य संज्ञा, तृतीयस्य भागस्य संज्ञा अभिव्यक्तियोग्यत्वम् इति। नाम विषयाभिव्यक्तियोग्यत्वम् इदमेव इत्यर्थः। अस्मादेव विषयाभिव्यक्तिर्भवति, अंतःकरणस्य अस्माद् भागादेव विषयाभिव्यक्तिर्भवति इत्यतः इदमेव अयमेव भागः विषयाभिव्यक्तियोग्यत्वम् इत्युच्यते। एवं अंतःकरणस्य त्रयो भागाः कृताः। इदानीम् अस्मिन् अंतःकरणे चैतन्यं प्रतिबिम्बति इत्येतत् स्पष्टम्। अंतःकरणस्य अतिस्वच्छत्वात् अस्मिन् अंतःकरणे चैतन्यं प्रतिबिम्बति इत्येतत्तु वयं सर्वे जानीमः। तस्य च त्रिभागस्य अंतःकरणस्य अतिस्वच्छत्वात् चैतन्यं तत्र अभिव्यज्यते। एवं त्रिभागस्य अंतःकरणस्य पूर्वोक्तं यत् अंतःकरणं यस्य पूर्वोक्ताः त्रयो भागाः सन्ति, तादृशस्य अंतःकरणस्य अतिस्वच्छत्वात् इदम् अंतःकरणम् अतिस्वच्छं भवति। तस्मात् तत्र चैतन्यम् अभिव्यज्यते। नाम चैतन्यस्य अभिव्यक्तिर्भवति, चैतन्यस्य प्रतिबिम्बो भवति। तस्य च अभिव्यक्तस्य चैतन्यस्य एकत्वे अपि अभिव्यञ्जकान्तःकरणभागभेदात् त्रिधा व्यपदेशो भवति। इदम् अभिव्यक्तं चैतन्यं नाम अंतःकरणे अभिव्यक्तं चैतन्यं यद्यपि वस्तुगत्या तत् एकमेव चैतन्यं, तथापि अभिव्यञ्जकान्तःकरणभागभेदात् अभिव्यञ्जक चैतन्यम् अभिव्यज्यते। अभिव्यञ्जकः कः इत्युक्ते अंतःकरणं। नाम प्रतिबिम्बः कुत्र भवति इत्युक्ते अंतःकरणे भवति। इत्युक्ते अंतःकरणम् अभिव्यञ्जकं भवति। अभिव्यञ्जक अंतःकरणभागभेदात् अभिव्यञ्जके अंतःकरणे भागाः सन्ति, त्रयो भागाः सन्ति। एवं तस्य भेदात् चैतन्यस्य अपि एकस्यैव चैतन्यस्य त्रिधा व्यपदेशो भवति। नाम तस्यैव त्रीणि नामानि भवन्ति। एकमेव अंतःकरणं त्रिभिर्नामभिः उच्यते, तस्यापि भेदः क्रियते। कर्तृभागावच्छिन्नचिदंशः प्रमाता, तत्र कर्तृभागावच्छिन्नः चिदंशः चैतन्यांशः, सः चैतन्यांशः यः कर्तृभागे वर्तते, नाम कर्तृभागे अंतःकरणस्य कर्तृभागे प्रतिबिंबितं यत् चैतन्यम् अस्ति, सः प्रमाता इत्युच्यते। तस्य संज्ञा प्रमाता इति। नाम अहंकारे कर्तृभागः एव अहंकारः इत्युक्तः।
अहंकारे यच्चैतन्यं वर्तते सः प्रमाता इत्युच्यते। क्रियाभागावच्छिन्नचिदंशः प्रमाणम्। अंतःकरणस्य यः क्रियाभागो वर्तते, क्रिया इत्युक्ते किं? दण्डायमानः भागः। विषय शरीरयोः अन्तराले यः भागो वर्तते सः भागः क्रियाभागः इति व्यपदिष्टः। तादृश क्रियाभागावच्छिन्नचिदंशः, क्रियाभागे यः चिदंशो वर्तते तस्य प्रमाणम् इति संज्ञा। तस्य क्रियाभागस्य अपरं नाम वर्तते वृत्तिज्ञानम् इति। तस्मिन् वर्तमानस्य चैतन्यस्य, तस्मिन् अभिव्यज्यमानस्य चैतन्यस्य नाम वर्तते प्रमाणम् इति। विषयगतः अभिव्यक्ति योग्यत्व भागावच्छिन्न चिदंशः प्रमितिः इति। इदानीं तृतीयः भागः अभिव्यक्ति योग्यत्व भागावच्छिन्नः चिदंशः। यः भागः अभिव्यक्ति योग्यत्व भागे वर्तते, यः यच्चैतन्यम् अभिव्यक्ति योग्यत्वाख्ये अंतःकरणस्य भागे वर्तते, तच्चैतन्यं चैतन्यस्य सः भागः विषयगतो वर्तते। सः विषयगतः भागः नाम तद् अंतःकरणं विषयगतम्, अंतःकरणस्य सः भागः विषयदेशे वर्तते इत्युक्ते तस्मिन् अभिव्यज्यमानं चैतन्यम् अपि विषयगतं स्यात्, विषयदेशे वर्तमानं स्यात्। तादृशः भागः प्रमितिः इत्युच्यते। प्रमितिः इति तस्य संज्ञा। प्रमितिः, प्रमितिः नाम प्रमा इत्यर्थः। प्रमा प्रमितिः इत्यर्थ अनर्थान्तरम्। प्रमितिः इत्युच्यते। प्रमेयं तु विषयगतं ब्रह्मचैतन्यम् एव अज्ञातम्। इदानीं प्रमेयं किम्? प्रमेयं नाम प्रमाणस्य प्रमायाः विषयः प्रमेयम् इत्युच्यते। प्रमेयं तु विषयगतं ब्रह्मचैतन्यम् एव अज्ञातम्। विषये विषयदेशे यद् ब्रह्मचैतन्यं वर्तते, नाम ब्रह्मचैतन्यं सर्वत्र वर्तते। सर्वत्र वर्तमानं ब्रह्मचैतन्यं विषयदेशे अपि स्यात्। नाम विषयः इत्युक्ते घटः, घटः इत्युक्ते घटदेशे अपि ब्रह्मचैतन्यं वर्तते। विषयगतं ब्रह्मचैतन्यं नाम घटावच्छिन्नं यद् ब्रह्मचैतन्यम् अस्ति, घटदेशे यद् ब्रह्मचैतन्यम् अस्ति, घटस्य अधिष्ठानभूतं यद् ब्रह्मचैतन्यं वर्तते तत् अज्ञातं सत् प्रमेयं भवति। नाम यावत्पर्यन्तं तद् अज्ञानेन आवृतं तिष्ठति तावत्पर्यन्तं तत् प्रमेयम् इत्युच्यते। विषयगतं ब्रह्मचैतन्यम् अज्ञातं सत् प्रमेयम् इत्युच्यते। अज्ञातं नाम यावत्पर्यन्तं तस्य अज्ञानं न अपसारितं तावत्पर्यन्तं तस्य प्रमेयम् इति नाम। किन्तु यदा तद् ज्ञातं भवति, नाम तस्य अज्ञानं गतं, तदेव च ज्ञातं सत् फलम्। तदेव इत्युक्ते ब्रह्मचैतन्यम् एव यत् पूर्वम् अज्ञातम् आसीत्, इदानीं ज्ञातं सत्
नाम तस्य अज्ञानम् अपगतम् अभिव्यक्तं सत् ज्ञातम् इत्युक्ते अभिव्यक्तं निवृत्तावरणम् इत्यर्थः निवृत्तावरणं सत् फलम् इत्युच्यते ज्ञानस्य फलम् इत्युच्यते एवं प्रक्रिया वर्तते अग्रे पश्यामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ